अथ हैमवते तटान्तरे बदरीषण्डविशेषमण्डितम् परमाश्रममाश्रयं श्रियः सकलज्ञः सददर्श विश्रुतम् हिमवर्षरविप्रभासहाः पृथुसत्रप्रथिताद्विजाश्रयाः अपि विष्णुपदस्पृशोलसन् उभये यत्र विचित्रशाखिनः श्रवणामृतगीर्गणैर्द्विजैः शुकमुख्यैः शुभपक्षिभिर्युतम् कमलेष्टतमस्थिरान्तरैः अपि हंसैः परमैरमेचकैः सुमनो निकरेण पूरितम् स्वमनोभीष्टदमल्पदुर्गमम् अपरस्परमत्सरप्रजम् ननु वैकुण्ठमिवाच्युतालयम् तमिमम् प्रविशन्तमाश्रमम् व्यधिकत्रिंशदुदारलक्षणम् गुणसारविदः कुतूहलात् अवलोक्यर्षय इत्यचिन्तयन् कनकातुलतालसन्निभः कमलाक्षो विमलेन्दुसन्मुखः गजराजगतिर्महाभुजः प्रतियान्कोऽयमपूर्वपूरुषः अतिशान्तवपुर्निशाकरः स्वयमेकान्तखरो दिवाकरः इति नास्य गुणार्णवाकृतेः उपमानं भुवनेषु लभ्यते परमाश्रमिणां गतश्रमो ननु चिह्नानि बिभर्ति धीरधीः अपि मानुषभावविग्रहो विपुलं विस्मयमातनोति नः चतुरश्चतुराननः स्वयं पवनो वावृतिरूप आवृजन् श्रुतिनाथ दिदृक्षयान्यथा न खलु स्यान्निखिलाग्र्यलक्ष्मवान् अवलोकितलक्षणः सतैः इति सञ्चिन्त्य कुतूहलाकुलैः अविलम्बगतिर्न्यशामयत् तरुमारात् सुरपादपोत्तमम् मसृणत्वचमुन्नतं ततं बहुशाखाफणसूनरत्नकम् भगवन्तमनन्तमन्तिके स्थितमीशस्य निषेवणाय वा अतिचित्रविचित्रपत्रिणं बहुवर्णं हरिगो निवारकम् मुनिनन्दनमिन्दिरापतेः अधिकेष्टं पततामिवाधिपम् अमृतात्ममहाफलप्रदं दुरवापं हरिभक्तिवर्जितैः श्रितसाधुपुराणभारतं निगमं मूर्तमिवोरुशाखिनम् अथ तस्य सवेदिकान्तरे सुविशाले विमले मनोहरे अवलोकितवाननन्तधीः दिवि देवानिव तापसोत्तमान् अपि सप्ततया विराजितान् गतसङ्ख्यान् गुणिनो गुणोज्झितान् अपि मन्युमदादिवर्जितान् गतभोगान् पवनाशनान् सदा मुनिमण्डलमध्यवर्तिनं त्रिजगन्मण्डलमण्डनायितम् इह सत्यवती सुतं हरिं परिपूर्णप्रमतिः समैक्षत निजहृत्कमलेति निर्मले सततं साधु निशामयन्नपि अवलोक्य पुनः पुनर्नवं तमसौ विस्मित इत्यचिन्तयत् अगणय्य गुणार्णवो मलः स हि नारायण एष केवलम् विधिनानुसृतं पराशरात् सुषुवे सत्यवती किलात्रयम् धवलेस्य मनः पयोनिधौ सदनुक्रोशगिरीन्द्रलोलिते प्रकटीभवति स्म सुन्दरी दयिता दैत्यरिपोस्त्रयीमयी इत एव पुराणगौरगौ समहाभारतपारिजातके सति जातवती व्यजायत
प्रवरं सूत्रगणामृतं स्वयं निरवग्रहमुर्वनुग्रहं विदधत् पाण्डुसुतादिसज्जने अवनाववनाय संविदां सुचिरायैष चचार चारुगीः अधुना कलिकालवृत्तये सविते वक्षणदानुवृत्तये जनदृग्विषयत्वमत्यजद् भगवानाश्रममावसन्निमम् तदिदं वपुरस्य दृश्यते दलितेन्दीवरसुन्दरद्युति परमाजिनयोगपीठगं मम चेतो नयनाभिनन्दनम् अगणेयगुणैः सुपूरितं परिपूर्णागणितात्मसद्गुणैः इदमस्तसमस्तदूषणं सच्चिदानन्दमयं हि केवलम् कमलासनानिरैः विहगाहीन्द्रशिवेन्द्रपूर्वकैः पदपद्मरजोऽस्य धारितं शिरसा हन्तवहाम्यहं मुहुः प्रणमामि पदद्वयं विभोः ध्वजवज्राङ्कुशपद्मचिह्नवत् निजमानसरागपीडनात् अरुणीभूतमिवारुणं स्वयं ननु केवलमेव वैष्णवं श्रितवन्तः पदमात्मरोचिषा तमसोऽप्युभयस्य नाशका विजयन्ते नखरानवं रविम् सुकुमारतलाङ्गुलीमतोः पदयोरस्य निगूढगुल्फयोः उपमानमहो न दृश्यते कविवर्यैरितरेतरं विना उचितां गुरुतां दधत्क्रमात् शुचितेजस्वि सुवृत्तमुत्तमम् भजतोऽत्र च भाजयत्यदो विभुजङ्घायुगलं सरूपताम् अचलासनयोगपट्टिका वरकक्ष्या सकृदाप्तमिष्टदम् परितोऽपि हरिं स्फुरन्त्यहो अनिशं धन्यतमेति मे मतिः रुचिरेण वरैण चर्मणा रुचिराजद्युतिचारुरोचिषा परमोरुनितम्बसङ्गिना परमाश्चर्यतया विराज्यते तनु निम्न सुनाभिशोभिते वलिभे वारिजनाभ आदधे प्रतनावति सुन्दरे मृदौ उदरेऽस्मिन् जगदण्डमण्डलम् हृदये कृतसज्जनोदये सुविशाले मुनिवंशशेखरः उभयं वहति त्रयीमयं भगवान् ब्रह्म सुसूत्रमुत्तमम् असमेनधिके सुसाधिते निजताते रविराशिदेधिति प्रददौ त्रिजगज्जयध्वजं विधिरेतद्गलसङ्गिभूषणम् अरिवारिजलक्षणोल्लसत् सुकुमारारुणपाणिपद्मयोः पृथुपीवरवृत्तहस्तयोः उपमां नैव लभामहेनयोः भजतां वरतर्कमुद्रया द्यतिहस्ताग्रमबोधमेषितुः अधिजानुसमर्पितं परं कृतभूयो भयभङ्गमङ्गलम् सततं गलतास्वतश्रुतित्रित एनेव निकाममङ्कितः सुविडम्बितकम्बुरीक्ष्यते वररेखात्रयवान् गुरोर्गलः सकलास्तकलङ्ककालिम स्फुरदिन्दुप्रकरोरुविभ्रमम् अधरीकुरुते स्वशोभया वदनं देवशिखामणेरिदम् अरुणाश्मदलान्तरोल्लसन् नवमुक्तावलिमस्य लज्जयेत् हसतस्य तदन्तसन्ततिः परमश्रीररुणोष्ठरोचिषः द्विजवृन्दकृतं कुतूहलात् अनुयोगान्धुसहस्रमुत्तमम् इयमेकपदे सरस्वती श्रुतिभर्तुः परिपूरयत्यहो जलजायतलोचनस्य माम् अवलोकोऽयमुपेत्य लालयन् कुरुते परिरभ्यपूरितं
भुवनानन्दकरस्मितान्वितः उपकर्णममुष्य भासिता तुलसी मन्त्रयतीव लालिता मम नाथ पदं न मत्सरात् जलजाद्यानि हरेयुरित्यलम् विभवाभिभवोद्भवादिकं भुवनानां भुवनप्रभोर्भुवोः अनयोरपि दभ्रविभ्रमात् स भवाम्भोजभवात्मनां भवेत् त्रिजगत्तिलकालिकान्तरे तिलकोऽयं परभागमाप्तवान् हरिनीलगिरीन्द्रमस्तक स्फुटशोणोपलपङ्क्तिसन्निभः नवमम्बुधरं विडम्बयद् वरविद्युद्वलयं जगद्गुरोः अवलोक्य कृतार्थतामगां स जटामण्डलमण्डनं वपुः न रमापि पदाङ्गुलीलसन् नखधूराजदनन्त सद्गुणान् गणयेद् गणयञ्च नारतं परमान् कोऽस्य परो गुणान् वदेत् न कुतूहलिता कुतूहलं तनु मे नामवलोक्य सद्गुरोः स नवावरणाण्डदर्शिनो ग्रहबुद्ध्या मम निष्कुतूहलम् इति चिन्तयता महाधिया पदवीं बाह्यगतामतीयुषा समनो नयनैः पुरागतः तत आपे वपुषापि वेदराट् गुरुभक्तिभरानताकृतिः विरचय्याञ्जलिबन्धमञ्जसा क्षणमामुकुलीकृते क्षणः स गुरुं केवलमभ्यवन्दत विनयाभरणेन भूषितः स्फुटमष्टाङ्गविशिष्टचेष्टितः भगवत्तमपादपङ्कजे भगवान् सप्रणनाम भाग्यवान् स निरीक्ष्य पराशरात्मजः प्रणतं प्रेष्ठमशेष सद्गुणैः करयोर्युगलेन वल्गुना तमुदस्थापयदाशुपातिना अमितप्रमतिं श्रुतीश्वरः परिरेभे परिगृह्य तं द्रुतम् प्रणयामृतपूर्णमानसः स्मितवक्त्रः परिफुल्ललोचनः यमजाम्युदवाह ऊर्जितो यदि जाम्बूनदवारि संवृजेत् कनकद्युतिमध्वसङ्गवान् उपमीयेत सतेन नीलभाः यदि राजविभूषणैर्युतौ द्विजवर्यान्वयजाविमौ हरि नृपगोत्रभुवोः पुरात्मनोः स्फुटतुल्या उपगूढयोर्मिथः इदमापशुकोऽपि लालनं न समग्रं जगतां पितुः पितुः अलभिष्टयदेश धन्य इत्यति कौतूहलमापि तापसैः अमुष्य शिष्या विनयेन तस्मै गुरोरभिप्रायविदो विदग्धाः तदानुरूपं ददुरासनं ते चतुर्मुखा एव मुकुन्ददासाः आस्यतामित्युदीर्योपविष्टे सत्यवत्याः सुते सत्यवाची मानयन् मन्दहासावलोकैः तान् मुनीन्द्रानिहोपाविशत्सः अवगम्य तं मुनिगणावरिष्ठतो विधिवद्व्यधुर्विधिविदोऽस्य माननाम् अपि सत्कथा श्रुतिसुखाः कवीन्द्रयोः अनयोर्निशम्य परमां मुदं ययुः सज्ञानायानन्दविज्ञानमूर्ति प्राप्तौ पृथ्वीमाश्रमे तत्र तावत् जाज्वल्येते विष्णुवायुस्मदेवौ वेदौ व्यासानन्दतीर्थाभिधानौ इति श्रीमत्कविकुलतिलक त्रिविक्रम पंडिताचार्य सुत श्रीनारायण पंडिताचार्य विरचिते श्रीसुमध्वविजये महाकाव्ये आनन्दाङ्के सप्तमः सर्गः।